श्री गणेशाय नमः। ओम कोटिलिंगेश्वरं वंदे महामृत्युंजयं शिवं। पुष्पदंत उवाच महिम्नः पारन्ते परम विदुषो यद्य सदृशे स्तुतिर्ब्रह्मादीनामपि तदवसन्नात्वयि गिरः अथा वाच्यः सर्वः स्वमतिपरिणामावधिगृणन् ममाप्येष स्तोत्रे हर निरपवादः परिकरः अतीतः पन्थानन्तवच महिमा वाङ्मनसयो रतद्व्यावृत्यायं च कृतमभिधत्ते श्रुतिरपि सकस्य स्तोतव्यः कतिविधगुणः कस्य विषयः पदे त्वर्वाचीने पतति न मनः कस्य न वचः मधुस्थीता वाचः परममृतं निर्मितवतः तव ब्रह्मन् किं वा कपि सुरगुरोर्विस्मयपदम् मम त्वेतां वाणीं गुणकथन पुण्येन भवतः पुनामीत्यर्थेऽस्मिन् पुरमथन बुद्धिर्व्यवसिता तवैश्वर्यं यत्तज्जगदुदयरक्षाप्रलयकृत् त्रयीवस्तु व्यस्तन्ति सृषु गुणभिन्नासु तनुषु अभव्या नामस्मिन् वरद रमणीयां रमणीं विहन्तुं व्याक्रोशीं विदधत इहैके जडधियः किमीहः किङ्कायः स खलु किमुपायः त्रिभुवनम् किमाधारो धाता सृजति किमुपादान इति च अतर्क्यैश्वर्ये त्वय्यनवसरदुःखो हतधियः उतर्कोऽयं कांस्तिन्मुखरयति मोहाय जगतः अजन्मानो लोकाः किमवयवन्तोऽपि जगता मधिष्ठातारं किं भवविधिरनादृत्य भवति अनीशो वा कुर्याद्भुवनजननेकः परिकरो यतो मन्दत्वं प्रत्यमरवरसंशेरत इमे त्रयी साङ्ख्यं योगः पशुपतिमतं वैष्णवमिति प्रभिन्ने प्रस्थाने परमिदमतः पथ्यमिति च रुचीनां वैचित्र्यादृजुकुटिलनापथजुषान् नृणामेको गम्यस्त्वमसि पयसा मरणव इव महोक्षः खट्वाङ्गं परशुरदिनं भस्मफणिनः कपालं चेति यत्तव वरदतन्त्रोपकरणम् सुरात्तान्तामृद्धिं ददति तु भवद्भ्रुप्रणिहितान् न हि स्वात्मा रामं विषयमृगतृष्णा भ्रमयति ध्रुवं कश्चित् सर्वं सकलमपरस्त्वध्रुवमिदम् परो द्रव्याद्रव्ये जगति गदति व्यस्तविषये समस्तेऽप्येतस्मिन् पुरमथनतैर्विस्मित इव त्वं जर्हे मित्वान्न खलु ननु धृष्टा मुखरता तवैश्वर्यं यत्नाद्यदुपरि विरिञ्चिर्हरिरथ परिच्छेत्तुं याता वनलमनलस्कन्धवपुषः ततो भक्तिश्रद्धा भरगुरुगृणद्भ्यां गिरितयत् वयन्तस्थेताभ्यां तव किमनुवृत्तिर्न फलति अयत्नादापाद्यत्रिभुवनमवैरव्यतिकरन् दशास्यो यद्बाहून भृतरणकण्डूपरवशान् शिरः पद्मश्रेणीरचितचरणाम्भोरुहबले स्थिरायास्त्वद्भक्तेस्त्रिपुरहरविस्फूर्जितमिदम् अमुष्यत्वत्सेवासमधिगतसारं भुजवनं बलात्कै